भगवते रुद्राय ॐ नमस्ते रुद्रमन्यवतोतैषवे नमः नमस्ते अस्तु सुन्दने बाहुभ्यामतते नमः यात ईशपदमा शिवं भववदे धनुः शिवाचरव्या यातपतया न रुद्रमृया याते रुद्रशिवातनोरघोरापापकाशिनी तया नस्तनभाषन्तमजागृशन्ताभिषाकशीः यामिशङ्करशन्तहस्ते विवरसस्तवे शिवाङ्गरत्रताङ्कुरमाशिकं श्रेः परशं जगतो शिवेन वदधात्पाकर्षाश्चावधामसि यथा नः सर्वमिज्जगत यक्ष्मकं समनाशतो अध्यवोच तद्वक्ताः प्रथमो देव्यो विजगो हेकुस्तु सर्वाण्यम्बजन् सर्वाश्चयादधान्यः असव्यस्ताम्रो अरुणपतवभ्रस्तु मङ्गलः ये चेमागं रुद्राविदो चक्षुश्रुताः सहस्रशो वैशाखं धेडहेमहि असव्यावसर्पतनैरग्रेवा विलोहितः उतैनं गोपादृशन्नदृशन्नुतार्यः उतैनं विश्वाभूतान् दृष्टावृडयाजनः नमास्तु नैरग्रेवाय सहस्राक्षाय मेढुषे अधो ये सुत्वानाहं तेभ्यो करन्नमः प्रपञ्चतन्मनस्तु भूयोरात्यो